Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam Dashakam 42 Sloka 7. भिया तदा किंचित अजानताम किंचिदजानताम इदम भिया तदा किंचिदजानतामिदम भिया तदा किंचिदजानतामिदम् कुमारकाणां अति दुर्घटं वचः कुमारकाणामति दुर्घटं वचः भिया तदा किंचिदजानतामिदम् कुमारकाणामति दुर्घटं वचः भिया तदा किंचिदजानतामिदम् कुमारकाणामति दुर्घटं वचः भिया तदा किंचिदजानतामिदम् कुमारकाणामति दुर्घटं वचः भवत्प्रभाव अविदुरैः इतिरीरितम् भवत्प्रभावाविदुरैरितीरितम् मनाक् इव मनागिव असंख्यत दृष्टपूतनैः मनागिवाशंख्यत दृष्टपूतनैः भवत्प्रभावाविदुरैरितीरितम् मनागिवाशंख्यत दृष्टपूतनैः धिया तदा किंचिदजानतामिदम् कुमारकाणामति दुर्घटं वचः भवत्प्रभावाविदुरैरितीरितम् मनागिवाशंख्यत दृष्टपूतनैः धिया तदा किंचिदजानतामिदम् कुमारकाणामति दुर्घटं वचः भवत्प्रभावाविदुरैरितीरितम् मनागिवाशंख्यत दृष्टपूतनैः धिया तदा किंचिदजानतामिदम् कुमारकाणामति दुर्घटं वचः भवत्प्रभावाविदुरैरितीरितम् मनागिवाशंख्यत दृष्टपूतनैः धिया तदा किंचिदजानतामिदम् कुमारकाणामति दुर्घटं वचः भवत्प्रभावाविदुरैरितीरितम् मनागिवाशंख्यत दृष्टपूतनैः धिया तदा किंचिदजानतामिदम् कुमारकाणामति दुर्घटं वचः भवत्
भवत्प्रभावविदुरैरितीरितम् मनागिवाशङ्क्यत दृष्टपूतनैः धिया तदा किञ्चिदजानतामिदम् कुमारकाणामतिदुर्घटम् वचः भवत्प्रभावा विदुरैरितीरितम् मनागिवाशङ्क्यत दृष्टपूतनैः।